अभी विष्णु भगवान ने स्वयं ये 1000 नाम की रचना की। शिव सहस्र नाम जो है, 1000 नाम शंकर जी के, इसके रचनाकार भगवान विष्णु है। आज जो भी सहस्र नाम पाठ होता है, सहस्र नाम से आहुतियां होती है, हम लोग जो मंदिरों में निरंतर पाठ करते हैं, शिव सहस्र नाम एक ही है, एक ही पाठ है। उस पाठ की रचना भगवान नारायण ने की है और विष्णु सहस्र नाम की रचना शंकर जी ने की है। एक दूसरे की महिमा। विष्णु सहस्र नाम जो है, विष्णु के 1000 नाम, इसका रचना भगवान शिव ने किया है। जब आप विष्णु सहस्र नाम पढ़ोगे, अस्य श्री विष्णु सहस्र नाम स्तोत्रस्य शिव ऋषि ऐसे आएगा। उसका बनाने वाले कौन? और जब शिव सहस्र नाम पढ़ाओगे तो नारायण ऋषि, किसने बनाया? अब भगवान नारायण ने स्वयं अपने मुख से शिव के नाम बनाए हो तो वो एक एक नाम कितनी शक्तिशाली और कितने ताकतवर होंगे, सोचिए। ओम स्थिराय नमः, ओम स्थानवे नमः, ओम प्रभवे नमः, ओम भीमाय नमः, ओम प्रबराय नमः, ओम वरदाय नमः, ओम वराय नमः, ओम सर्वात्मने नमः, ओम सर्वविख्याताय नमः, ओम सर्वस्मै नमः। ओम। देखो, आपको एक अच्छी बात बोलता हूँ। वो लड़का माइक। थोड़ा सा नीचे, ठीक। आपको एक बात बताता हूं। नारायण भगवान ने तो हिमालय में मानसरोवर में कमल तोड़ तोड़ के चढ़ाए। कम से कम हम भाव पुष्प तो चढ़ा सकते हैं। ऐसे भाव करिए कि आपके हाथ में एक सोने की थाली है, उसमें 1000 कमल है और आप एक एक कमल लेके भगवान के दिव्य ज्योतिर्स्वरूप पर चढ़ा रहे हैं और प्रसन्न होके भगवान आपके सिर पर हाथ रख के आपको खूब आशीर्वाद दे रहे हैं। ऐसे भाव करके ये नाम सुनिए। ये भाव आपको जरूर अति विशेष लाभ प्रदान करेगा। ऐसे भाव करके आप भी एक एक पुष्प चढ़ाइए, एक एक पुष्प चढ़ाइए और नाम सुनते जाइए, आपका भी कल्याण हो जाएगा। ओम स्थिराय नमः, ओम स्थानवे नमः, ओम प्रभवे नमः, ओम भीमाय नमः, ओम प्रबराय नमः, ओम वरदाय नमः, ओम वराय नमः, ओम सर्वात्मने नमः, ओम सर्वविख्याताय नमः, ओम सर्वस्मै नमः, ओम सर्वकराय नमः, ओम भवाय नमः, ओम जटिने नमः, ओम चर्मिणे नमः, ओम शिखण्डिने नमः, ओम सर्वांगाय नमः, ओम सर्वभावनाय नमः, ओम हराय नमः, ओम हरिणाक्षाय नमः, ओम सर्वभूतहराय नमः, ओम वृत्तये नमः, ओम प्रभवे नमः, ओम निवृत्तये नमः, ओम नियताय नमः, ओम शाश्वताय नमः, ओम ध्रुवाय नमः, ओम श्मशानवासिने नमः, ओम भगवते नमः, ओम खेचराय नमः, ओम गोचराय नमः, ओम आनंदाय नमः, ओम अभिवाद्याय नमः, ओम महाकर्मणे नमः, ओम तपस्विने नमः, ओम भूतभावनाय नमः, ओम उन्मत्तवेश प्रचन्नाय नमः, ओम सर्वलोक प्रजापतये नमः, ओम महारूपाय नमः, ओम महाकायाय नमः, ओम वृषरूपाय नमः, ओम महायशसे नमः, ओम महात्मने नमः, ओम सर्वभूतात्मने नमः, ओम विश्वरूपाय नमः, ओम महाहनवे नमः, ओम लोकबालाय नमः, ओम अंतर्हितात्मने नमः, ओम प्रसादाय नमः, ओम हयगर्दभये नमः, ओम पवित्राय नमः, ओम महते नमः, ओम नियमाय नमः, ओम नियमाश्रिताय नमः, ओम सर्वकर्मणे नमः, ओम स्वयंभूताय नमः, ओम आदये नमः, ओम आदिकराय नमः, ओम निधये नमः, ओम सहस्राक्षाय नमः, ओम विशालाक्षाय नमः, ओम सोमाय नमः, ओम नक्षत्र साधकाय नमः, ओम चंद्राय नमः, ओम सूर्याय नमः, ओम शनये नमः, ओम केतवे नमः, ओम ग्रहाय नमः, ओम ग्रहपतये नमः, ओम वराय नमः, ओम अत्रये नमः, ओम अत्रया नमस्कर्त्रे नमः, ओम मृगबाणार्पणाय नमः, ओम अनगाय नमः, ओम महातपसे नमः, ओम घोरतपसे नमः, ओम अधीनाय नमः, ओम दीनसाधकाय नमः, ओम संवत्सराय नमः, ओम मासाय नमः, ओम प्रमाणाय नमः, ओम परमतपसे नमः, ओम योगिने नमः, ओम योज्याय नमः, ओम महाबीजाय नमः, ओम महारेतसे नमः, ओम महाबलाय नमः, ओम सुवर्णरेतसे नमः, ओम सर्वज्ञाय नमः, ओम सुबीजाय नमः, ओम बीजभागनाय नमः, ओम दशभागवे नमः, ओम अनिमिषाय नमः, ओम नीलकण्ठाय नमः, ओम उमापतये नमः, ओम विश्वरूपाय नमः, ओम स्वयं श्रेष्ठाय नमः, ओम बलवीराय नमः, ओम अबलाय नमः, ओम गणाय नमः, ओम गणकर्त्रे नमः, ओम ॐ गणपतये नमः ॐ दिग्वाससे नमः ॐ कामाय नमः ॐ मन्त्रविदे नमः ॐ परमाय नमः ॐ मन्त्राय नमः ॐ सर्वपापकराय नमः ॐ हराय नमः ॐ कमण्डलूधराय नमः ॐ दन्विने नमः ॐ बाणहस्ताय नमः ॐ कपालवते नमः ॐ असनिने नमः ॐ शतग्निने नमः ॐ खङ्गिने नमः ॐ पट्टिचिने नमः ॐ आयुधिने नमः ॐ महते नमः ॐ शुभहस्ताय नमः ॐ स्वरूपाय नमः ॐ तेजसे नमः ॐ तेजस्करनिधये नमः ॐ उष्णीषिणे नमः ॐ सुवक्त्राय नमः ॐ उदग्राय नमः ॐ विनताय नमः ॐ दीर्घाय नमः ॐ हरिकेशाय नमः ॐ सुतीर्थाय नमः ॐ कृष्णाय नमः ॐ शृगालरूपाय नमः ॐ सिद्धार्थाय नमः ॐ मुण्डाय नमः ॐ सर्वशुभकराय नमः ॐ अजाय नमः ॐ बहुरूपाय नमः ॐ गन्धधारिणे नमः ॐ कपर्दिने नमः ॐ ऊर्ध्वरेतसे नमः ॐ ऊर्ध्वलिङ्गाय नमः ॐ ऊर्ध्वशायिने नमः ॐ नभस्थलाय नमः ॐ त्रिजटाय नमः ॐ चौरवाससे नमः ॐ रुद्राय नमः ॐ सेनापतये नमः ॐ विभवे नमः ॐ अहश्चराय नमः ॐ नक्तञ्चराय नमः ॐ दिग्ममन्यवे नमः ॐ सुवर्चसे नमः ॐ गजग्ने नमः ॐ दैत्यग्ने नमः ॐ कालाय नमः ॐ लोकदात्रे नमः ॐ गुणाकराय नमः ॐ सिंहशार्दूलरूपाय नमः ॐ आर्धचर्माम्बरावृताय नमः ॐ कालयोगिने नमः ॐ महानादाय नमः ॐ सर्वकामाय नमः ॐ चतुष्पथाय नमः ॐ निशाचराय नमः ॐ प्रेतचारिणे नमः ॐ भूतचारिणे नमः ॐ महेश्वराय नमः ॐ बहुभूताय नमः ॐ बहुधराय नमः ॐ स्वर्बाणवे नमः ॐ अमिताय नमः ॐ गतये नमः ॐ नृत्यप्रियाय नमः ॐ नित्यनर्ताय नमः ॐ नर्तकाय नमः ॐ सर्वलालसाय नमः ॐ घोराय नमः ॐ महातपसे नमः ॐ पाशाय नमः ॐ नित्याय नमः ॐ गिरिरुहाय नमः ॐ नभसे नमः ॐ सहस्रहस्ताय नमः ॐ विजयाय नमः ॐ व्यवसायाय नमः ॐ अतीन्द्रियाय नमः ॐ अकर्षणाय नमः ॐ दर्शनात्मने नमः ॐ यज्ञज्ञे नमः ॐ कामनाशकाय नमः ॐ दक्षयागापहारिणे नमः ॐ सुमहाय नमः ॐ मध्यमाय नमः ॐ तेजोपहारिणे नमः ॐ बलग्ने नमः ॐ मुदिताय नमः ॐ अर्थाय नमः ॐ अजिताय नमः ॐ अपराय नमः ॐ गम्भीराय नमः ॐ गभीराय नमः ॐ गभीरबलवागनाय नमः ॐ न्यग्रोधरूपाय नमः ॐ न्यग्रोधाय नमः ॐ वृक्षकर्णस्थितये नमः ॐ विभवे नमः ॐ सुतीक्ष्णदशनाय नमः ॐ महाकायाय नमः ॐ महाननाय नमः ॐ विस्मक्षेणाय नमः ॐ हरये नमः ॐ यज्ञाय नमः ॐ संयुगापीडपाकनाय नमः ॐ तीक्ष्णदापाय नमः ॐ हर्यस्वाय नमः ॐ सहाय नमः ॐ कर्मकालविदे नमः ॐ विष्णुप्रसादिताय नमः ॐ यज्ञाय नमः ॐ समुद्राय नमः ॐ बडबामुखाय नमः ॐ हुतासनसहाय नमः ॐ प्रशान्तात्मने नमः ॐ हुताशनाय नमः ॐ उग्रतेजसे नमः ॐ महातेजसे नमः ॐ जन्याय नमः ॐ विजयकालविदे नमः ॐ ज्योतिषामयनाय नमः ॐ सिद्धाय नमः ॐ सर्वविग्रहाय नमः ॐ शिखिने नमः ॐ मुण्डिने नमः ॐ जटिने नमः ॐ ज्वालिने नमः ॐ मूर्तिजाय नमः ॐ मूर्धकाय नमः ॐ बलिने नमः ॐ वेणविने नमः ॐ पणविने नमः ॐ तालिने नमः ॐ कलिने नमः ॐ कालकटङ्कटाय नमः ॐ ॐ नक्षत्रविग्रहमतये नमः ॐ गुणबुद्धये नमः ॐ लयाय नमः ॐ अगमाय नमः ॐ प्रजापतये नमः ॐ विश्वबाहवे नमः ॐ विभागाय नमः ॐ सर्वगाय नमः ॐ अमुकाय नमः ॐ विमोचनाय नमः ॐ सुसरणाय नमः ॐ हिरण्यकवचोद्भवाय नमः ॐ मेत्रजाय नमः ॐ बालचारिणे नमः ॐ महिचारिणे नमः ॐ स्तुत्याय नमः ॐ सर्वतूर्यनिनादिने नमः ॐ सर्वतोद्यपरिग्रहाय नमः ॐ व्यालरूपाय नमः ॐ गुहावासिने नमः ॐ गुहाय नमः ॐ मालिने नमः ॐ तरङ्गविदे नमः ॐ त्रिदशाय नमः ॐ त्रिकालदृशे नमः ॐ सर्वकर्मबन्धविमोचनाय नमः ॐ असुरेन्द्राणां बन्धनाय नमः ॐ युधशत्रुविनाशिने नमः ॐ साङ्ख्यप्रसादाय नमः ॐ दुर्वाससे नमः ॐ सर्वसाधुनिषेविताय नमः ॐ प्रस्कन्दनाय नमः ॐ विभागज्ञाय नमः ॐ अतुल्याय नमः ॐ यज्ञभागविदे नमः ॐ सर्वचारिणे नमः ॐ सर्ववासाय नमः ॐ दुर्वाससे नमः ॐ वासवाय नमः ॐ अमराय नमः ॐ हेमाय नमः ॐ हेमकराय नमः ॐ अयज्ञ सर्वधारिणे नमः ॐ धरोत्तमाय नमः ॐ लोहिताक्षाय नमः ॐ महाक्षाय नमः ॐ विजयाक्षाय नमः ॐ विशारदाय नमः ॐ सर्वकामदाय नमः ॐ सर्वकालप्रसादाय नमः ॐ शुबलाय नमः ॐ बलरूपदृशे नमः ॐ सङ्ग्रहाय नमः ॐ निग्रहाय नमः ॐ कर्त्रे नमः ॐ सर्पचीरनिवासाय नमः ॐ मुख्याय नमः ॐ अमुख्याय नमः ॐ देहाय नमः ॐ काहलये नमः ॐ सर्वकामपराय नमः ॐ सर्वदाय नमः ॐ सर्वतोमुखाय नमः ॐ आकाशनिर्विरूपाय नमः ॐ निपातिने नमः ॐ अवशाय नमः ॐ खगाय नमः ॐ रौद्ररूपाय नमः ॐ अंशवे नमः ॐ आदित्याय नमः ॐ बहुरश्मये नमः ॐ सुवर्चसिने नमः ॐ वसुवेगाय नमः ॐ महावेगाय नमः ॐ मनोवेगाय नमः ॐ निशाचराय नमः ॐ सर्वभाषिणे नमः ॐ श्रियाभाषिणे नमः ॐ पते। सकराय नमः ॐ अकराय नमः ॐ मुनये नमः ॐ आत्मनिरालोकाय नमः ॐ संभग्नाय नमः ॐ सहस्रदाय नमः ॐ पक्षिणे नमः ॐ पक्षरूपाय नमः ॐ अतीन्द्रियाय नमः ॐ विशाम्पतये नमः ॐ उन्मादाय नमः ॐ मदनाय नमः ॐ कामाय नमः ॐ अश्वत्थाय नमः ॐ अर्थकराय नमः ॐ यशसे नमः ॐ वामदेवाय नमः ॐ वामाय नमः ॐ प्राच्ये नमः ॐ दक्षिणाय नमः ॐ वामनाय नमः ॐ सिद्धयोगिने नमः ॐ महर्षये नमः ॐ सिद्धार्थाय नमः ॐ सिद्धसाधकाय नमः ॐ भिक्षणवे नमः ॐ भिक्षुरूपाय नमः ॐ विपनाय नमः ॐ मृतवे नमः ॐ अव्ययाय नमः ॐ महासेनाय नमः ॐ विशाखाय नमः ॐ षष्ठिभागाय नमः ॐ गवाम्पतये नमः ॐ वज्रहस्ताय नमः ॐ विष्कम्बिने नमः ॐ चमुस्तम्भनाय नमः ॐ वृत्तावृत्तकराय नमः ॐ तालाय नमः ॐ मदवे नमः ॐ मधुकलोचनाय नमः ॐ वाचस्पत्याय नमः ॐ वाचसनाय नमः ॐ आश्रमपूजिताय नमः ॐ ब्रह्मचारिणे नमः ॐ लोकचारिणे नमः ॐ सर्वचारिणे नमः ॐ विचारविदे नमः ॐ ईशानाय नमः ॐ ईश्वराय नमः ॐ कालाय नमः ॐ निशाचारिणे नमः ॐ पिनाकदृशे नमः ॐ निमितस्थाय नमः ॐ निमिताय नमः ॐ नन्दये नमः ॐ नन्दिकराय नमः ॐ हरये नमः ॐ नन्दीश्वराय नमः ॐ नन्दिने नमः ॐ नन्दराय नमः ॐ नन्दिवर्धनाय नमः ॐ बकहारिणे नमः ॐ निहन्त्रे नमः ॐ कालाय नमः ॐ ब्रह्मणे नमः ॐ पितामहाय नमः ॐ चतुर्मुखाय नमः ॐ चतुर्मुखाय नमः ॐ महालिङ्गाय नमः ॐ चारुलिङ्गाय नमः ॐ लिङ्गाध्यक्षाय नमः ॐ सुराध्यक्षाय नमः ॐ योगाध्यक्षाय नमः ॐ युगावहाय नमः ॐ बीजाध्यक्षाय नमः ॐ बीजकर्त्रे नमः ॐ अध्यात्मानुगताय नमः ॐ बलाय नमः ॐ इतिहासाय नमः ॐ सङ्कल्पाय नमः ॐ गौतमाय नमः ॐ निशाकराय नमः ॐ दम्बाय नमः ॐ अदम्बाय नमः ॐ वैदम्बाय नमः ॐ वश्याय नमः ॐ वशकराय नमः ॐ कलये नमः ॐ लोककर्त्रे नमः ॐ पशुपतये नमः ॐ महाकर्त्रे नमः ॐ अनौषधाय नमः ॐ अक्षराय नमः ॐ परब्रह्मणे नमः ॐ बलवते नमः ॐ शक्राय नमः ॐ नीतये नमः ॐ अनीतये नमः ॐ शुद्धात्मने नमः ॐ मान्याय नमः ॐ शुद्धाय नमः ॐ गतागताय नमः ॐ बहुप्रसादाय नमः ॐ सुष्वप्नाय नमः ॐ दर्पणाय नमः ॐ अमित्रजिते नमः ॐ वेदकराय नमः ॐ मन्त्रकराय नमः ॐ विदुषे नमः ॐ समरमर्दनाय नमः ॐ महामेघनिवासिने नमः ॐ महाघोराय नमः ॐ वंशिने नमः ॐ कराय नमः ॐ अग्निज्वालाय नमः ॐ महाज्वालाय नमः ॐ अतिधूम्राय नमः ॐ हुताय नमः ॐ हविषे नमः ॐ वृषणाय नमः ॐ शङ्कराय नमः ॐ वर्चस्विने नमः ॐ धूमकेतनाय नमः ॐ नीलाय नमः ॐ मङ्गलुप्ताय नमः ॐ शोभनाय नमः ॐ निरवग्रहाय नमः ॐ स्वस्तिदाय नमः ॐ स्वस्ति बाबाय नमः ॐ भागिने नमः ॐ भागकराय नमः ॐ लघवे नमः ॐ उत्सङ्गाय नमः ॐ महाङ्गाय नमः ॐ महागर्भपरायणाय नमः ॐ कृष्णवर्णाय नमः ॐ सुवर्णाय नमः ॐ सर्वदेविनामिन्द्रियाय नमः ॐ महापादाय नमः ॐ महाहस्ताय नमः ॐ महाकायाय नमः ॐ महायशसे नमः ॐ महामूर्ते नमः ॐ महामात्राय नमः ॐ महानेत्राय नमः ॐ निशालयाय नमः ॐ महान्तकाय नमः ॐ महाकर्णाय नमः ॐ महोष्टाय नमः ॐ महाहनवे नमः ॐ महानाथाय नमः ॐ महाकम्बवे नमः ॐ महाग्रीवाय नमः ॐ श्मशानवाजे नमः ॐ महावक्षसे नमः ॐ महोरस्काय नमः ॐ अन्तरात्मने नमः ॐ मृगालयाय नमः ॐ लम्बनाय नमः ॐ लम्बितोष्टाय नमः ॐ महामायाय नमः ॐ भयोनिधये नमः ॐ महादन्ताय नमः ॐ महादंशाय नमः ॐ महाजिह्वाय नमः ॐ महामुखाय नमः ॐ महानखाय नमः ॐ महारोम्णे नमः ॐ महाकेशाय नमः ॐ महाजटाय नमः ॐ प्रसन्नाय नमः ॐ प्रसादाय नमः ॐ प्रत्ययाय नमः ॐ गिरिशादनाय नमः ॐ स्नेहनाय नमः ॐ स्नेहनाय नमः ॐ अजिताय नमः ॐ महामुनये नमः ॐ वृक्षाकाराय नमः ॐ वृक्षकेतवे नमः ॐ अनलाय नमः ॐ वायुवाहनाय नमः ॐ गण्डनिले नमः ॐ मेरुधाम्ने नमः ॐ देवाधिपतये नमः ॐ अथर्वशीर्षाय नमः ॐ शामाश्याय नमः ॐ ऋक्सहस्रामितेक्षणाय नमः ॐ यजुपादभुजाय नमः ॐ गुह्याय नमः ॐ प्रकाशाय नमः ॐ जङ्गमाय नमः ॐ अमोघार्थाय नमः ॐ प्रसादाय नमः ॐ अभिगम्याय नमः ॐ सुदर्शनाय नमः ॐ उपकाराय नमः ॐ प्रियाय नमः ॐ सर्वाय नमः ॐ कनकाय नमः ॐ काञ्चनच्चभये नमः ॐ नाभये नमः ॐ नन्दिकराय नमः ॐ बाबाय नमः ॐ पुष्करस्तवतये नमः ॐ स्थिताय नमः ॐ द्वादशाय नमः ॐ त्रासनाय नमः ॐ आद्याय नमः ॐ यज्ञाय नमः ॐ यज्ञसमाहिताय नमः ॐ नक्ताय नमः ॐ कलये नमः ॐ कालाय नमः ॐ मकराय नमः ॐ कालपूजिताय नमः ॐ सगनाय नमः ॐ गणकाराय नमः ॐ भूतभागणसारथे नमः ॐ भस्मशयाय नमः ॐ भस्मगोत्रे नमः ॐ भस्मभूताय नमः ॐ दर्भे नमः ॐ गणाय नमः ॐ लोकपाय नमः ॐ अलोकाय नमः ॐ महात्मने नमः ॐ सर्वपूजिताय नमः ॐ शुक्लाय नमः ॐ त्रिशुक्लाय नमः ॐ सम्पन्नाय नमः ॐ शुचये नमः ॐ भूतनिषेविताय नमः ॐ आश्रमस्थाय नमः ॐ क्रियावस्थाय नमः ॐ विश्वकर्मपतये नमः ॐ वराय नमः ॐ विशालशाखाय नमः ॐ ताम्रोष्टाय नमः ॐ अम्बुजाय नमः ॐ सुनिश्चलाय नमः ॐ कपिलाय नमः ॐ कपिशाय नमः ॐ शुक्लाय नमः ॐ आयुषे नमः। नमः ॐ पराय नमः ॐ अपराय नमः ॐ गन्धर्वाय नमः ॐ अदितये नमः ॐ तार्क्षाय नमः ॐ स्विज्ञेयाय नमः ॐ सुशारदाय नमः ॐ परस्पदाय नमः ॐ देवाय नमः ॐ अनुकारिणे नमः ॐ सुबन्धवाय नमः ॐ तुम्बवीनाय नमः ॐ महाक्रोधाय नमः ॐ ऊर्ध्वरेतसे नमः ॐ जलेशयाय नमः ॐ उग्राय नमः ॐ वंशकराय नमः ॐ वंशाय नमः ॐ वंशनाथाय नमः ॐ आनन्दिताय नमः ॐ सर्वाङ्गरूपाय नमः ॐ मायाविने नमः ॐ सुहृदयाय नमः ॐ अनिलाय नमः ॐ अनलाय नमः ॐ बन्धनाय नमः ॐ बन्धकर्त्रे नमः ॐ सुबन्धन विमोचनाय नमः ॐ सयज्ञार्य नमः ॐ सकामार्य नमः ॐ महादंष्टाय नमः ॐ महायुधाय नमः ॐ बहुधा निन्दिताय नमः ॐ सर्वाय नमः ॐ शङ्कराय नमः ॐ शङ्कराय नमः ॐ मगनाय नमः ॐ अमरेशाय नमः ॐ महादेवाय नमः ॐ विश्वदेवाय नमः ॐ सुरारिग्ने नमः ॐ अहिर्बुध्न्याय नमः ॐ अनिलाभाय नमः ॐ चेकिताय नमः ॐ अभिषे नमः ॐ अजैकपाते नमः ॐ कपालिने नमः ॐ त्रिशङ्कवे नमः ॐ अजिताय नमः ॐ शिवाय नमः ॐ धन्वन्तरये नमः ॐ धूमकेतवे नमः ॐ स्कन्दाय नमः ॐ वैश्रवणाय नमः ॐ धात्रे नमः ॐ शक्राय नमः ॐ विष्णवे नमः ॐ भिन्नाय नमः ॐ त्वष्ट्रे नमः ॐ ध्रुवाय नमः ॐ धराय नमः ॐ प्रभावाय नमः ॐ सबगर्भाय नमः ॐ अर्यम्णे नमः ॐ सवित्रे नमः ॐ रवये नमः ॐ उषङ्गवे नमः ॐ विधात्रे नमः ॐ मान्धात्रे नमः ॐ भूतभावनाय नमः ॐ विभवे नमः ॐ वर्णविभाविने नमः ॐ सर्वकामगुणाभगाय नमः ॐ पद्मनाभाय नमः ॐ महागर्भाय नमः ॐ चन्द्रवक्त्राय नमः ॐ अनिलाय नमः ॐ अनलाय नमः ॐ बलवते नमः ॐ उपशान्ताय नमः ॐ पुराणाय नमः ॐ पुण्यचञ्चवे नमः ॐ नित्ये नमः ॐ कुरुकर्त्रे नमः ॐ कुरुभाषिणे नमः ॐ पुरुहूताय नमः ॐ गुणौषधाय नमः ॐ सर्वासियाय नमः ॐ दर्भचारिणे नमः ॐ सर्वप्राणीपतये नमः ॐ देवदेवाय नमः ॐ सुखाशक्ताय नमः ॐ सदसते नमः ॐ सर्वरत्नविदे नमः ॐ कैलासगिरिवासिने नमः ॐ हिमद्वद्गिरिसन्त्रयाय नमः ॐ कूलहारिणे नमः ॐ कूलकर्त्रे नमः ॐ बहुविद्याय नमः ॐ बहुप्रदाय नमः ॐ मणिजाय नमः ॐ बदकिने नमः ॐ वृक्षाय नमः ॐ बकुलाय नमः ॐ चन्दनाय नमः ॐ छन्दाय नमः ॐ सारग्रीवाय नमः ॐ महाजत्रवे नमः ॐ अलोलाय नमः ॐ महौषधाय नमः ॐ सिद्धार्थकारिणे नमः ॐ छन्दो व्याकरणोत्तर सिद्धार्थाय नमः ॐ सिंहनादाय नमः ॐ सिंहदंष्ट्राय नमः ॐ सिंहगाय नमः ॐ सिंहवागनाय नमः ॐ प्रभावात्मने नमः ॐ जगत्कालस्थानाय नमः ॐ लोकहिताय नमः ॐ तरवे नमः ॐ सारङ्गाय नमः ॐ नवचक्राङ्गाय नमः ॐ केतुमालिने नमः ॐ सभायनाय नमः ॐ भूतालयाय नमः ॐ भूतपतये नमः ॐ अहोरात्राय नमः ॐ अनिन्दिताय नमः ॐ सर्वभूत्रवाहित्रे नमः ॐ सर्वभूतनिलयाय नमः ॐ विभवे नमः ॐ भवाय नमः ॐ अमोघाय नमः ॐ संयताय नमः ॐ अश्वाय नमः ॐ भोजनाय नमः ॐ प्राणधारणाय नमः ॐ धृतिमते नमः ॐ मतिमते नमः ॐ दक्षाय नमः ॐ सत्कृताय नमः ॐ युगाधिपाय नमः ॐ गोपालाय नमः ॐ गोपतये नमः ॐ ग्रामाय नमः ॐ गोचर्मवचनाय नमः ॐ हरये नमः ॐ हिरण्यभागवे नमः ॐ प्रवेशिनां गुहापालाय नमः ॐ प्रकृष्टार्ये नमः ॐ महाहर्षाय नमः ॐ जितकामाय नमः ॐ जितेन्द्रियाय नमः ॐ गान्धाराय नमः ॐ सुभाषाय नमः ॐ तपःसक्ताय नमः ॐ रतये नमः ॐ नराय नमः ॐ महागीताय नमः ॐ महानृत्याय नमः ॐ अप्सरोगणसेविताय नमः ॐ महाकेतवे नमः ॐ महादातवे नमः ॐ नैकसानुचराय नमः ॐ छलाय नमः ॐ आवेदनीयाय नमः ॐ आदेशाय नमः ॐ सर्वगन्धसुखावहाय नमः ॐ तोरणाय नमः ॐ धारणाय नमः ॐ वाताय नमः ॐ परिदिने नमः ॐ पतिकेचराय नमः ॐ संयोगवर्धनाय नमः ॐ गुणाधिकवृद्धाय नमः ॐ अधिकवृद्धाय नमः ॐ नित्यात्मसहाय नमः ॐ देवासुरपतये नमः ॐ पत्ये नमः ॐ युक्ताय नमः ॐ युक्तभागवे नमः ॐ दिवि सुपर्वदेवाय नमः ॐ आषाढाय नमः ॐ सुषाढाय नमः ॐ ध्रुवाय नमः ॐ हरिणाय नमः ॐ हराय नमः ॐ आवर्धमान वपुषे नमः ॐ वसुश्रेष्ठाय नमः ॐ महापताय नमः ॐ विमर्शशिरोहारिणे नमः ॐ सर्वलक्षणरक्षिताय नमः ॐ अक्षरत्तयोगिने नमः ॐ सर्वयोगिने नमः ॐ महाबलाय नमः ॐ समाम्नायाय नमः ॐ असमाम्नायाय नमः ॐ तीर्थदेवाय नमः ॐ महारथाय नमः ॐ निर्जीवाय नमः ॐ जीवनाय नमः ॐ मन्त्राय नमः ॐ शुभाक्षाय नमः ॐ बहुकर्कसाय नमः ॐ रत्नप्रभूताय नमः ॐ रत्नाङ्गाय नमः ॐ महार्णवनिपानविदे नमः ॐ मूलाय नमः ॐ त्रिशूलाय नमः ॐ अमृताय नमः ॐ व्यक्ताव्यक्ताय नमः ॐ तपोनिधये नमः ॐ आरोगणाय नमः ॐ अधिरोधाय नमः ॐ शीलधारिणे नमः ॐ महायशसे नमः ॐ सेनाकल्पाय नमः ॐ महाकल्पाय नमः ॐ योगाय नमः ॐ युगकराय नमः ॐ हरये नमः ॐ युगरूपाय नमः ॐ महारूपाय नमः ॐ महागहनाय नमः ॐ वदाय नमः ॐ न्यायनिर्वपणाय नमः ॐ पादाय नमः ॐ पण्डिताय नमः ॐ अचलोपमाय नमः ॐ बहुमालाय नमः ॐ महामालाय नमः ॐ शशिहर सुलोचनाय नमः ॐ विस्तारलवणकूप। रूपाय नमः वाम त्रियुगाय नमः वाम सफलोदयाय नमः वाम त्रिनेत्राय नमः वाम ईशानांगाय नमः वाम मणिविद्याय नमः वाम जटाधराय नमः वाम बिन्दवे नमः वाम विसर्गाय नमः वाम सुमुखाय नमः वाम सराय नमः वाम सर्वायुधाय नमः वाम सहाय नमः वाम निवेदनाय नमः वाम सुखजाताय नमः वाम सुगंधाराय नमः वाम महाधनुषे नमः वाम गंधपालि भगवते नमः वाम सर्वकर्मोत्थानाय नमः वाम मंताल बगुल भागवे नमः वाम सकलाय नमः वाम सर्वलोचनाय नमः वाम तलस्थालाय नमः वाम करस्थालिने नमः वाम ऊर्ध्व संहननाय नमः वाम महते नमः वाम छत्राय नमः वाम सुच्छत्राय नमः वाम विख्यातलोकाय नमः वाम सर्वाश्रयक्रमाय नमः वाम मुण्डाय नमः वाम विरूपाय नमः वाम विकृताय नमः वाम दण्डिने नमः वाम कुण्डिने नमः वाम विकुर्बाणाय नमः वाम हर्यक्षाय नमः वाम ककुबाय नमः वाम वज्रिणे नमः वाम शतजिह्वाय नमः वाम सहस्रपदे नमः वाम सहस्रमूर्ते नमः वाम देवेन्द्राय नमः वाम सर्वदेवमयाय नमः वाम गुरवे नमः वाम सहस्रबाहवे नमः वाम सर्वांगाय नमः वाम शरण्याय नमः वाम सर्वलोककृते नमः वाम पवित्राय नमः वाम त्रिककुन्मन्त्राय नमः वाम कनिष्ठाय नमः वाम कृष्णपिङ्गलाय नमः वाम ब्रह्मदण्ड विनिर्मात्रे नमः वाम शतग्निवास शक्तिमते नमः वाम पद्मगर्भाय नमः वाम महागर्भाय नमः वाम ब्रह्मगर्भाय नमः वाम जलजोद्भवाय नमः वाम गभस्तये नमः वाम ब्रह्मकृते नमः वाम ब्रह्मिणे नमः वाम ब्रह्मविदे नमः वाम ब्राह्मणाय नमः वाम गतये नमः वाम अनन्तरूपाय नमः वाम नैकात्मने नमः वाम स्वयंभुवदिग्मतेजसे नमः वाम ऊर्ध्वगात्मने नमः वाम पशुपतये नमः वाम गातरं हसे नमः वाम मनोजवाय नमः वाम चन्दनिने नमः वाम पद्मनाडाग्राय नमः वाम सुरभ्युत्तारणाय नमः वाम नराय नमः वाम कर्णिकार महास्रग्मिणे नमः वाम नीलमौलये नमः वाम पिनाकदृशे नमः वाम उमापतये नमः वाम उमाकान्ताय नमः वाम जाह्नवीदृशे नमः वाम उमाद्वाय नमः वाम वरवराहाय नमः वाम वरदाय नमः वाम वरेण्याय नमः वाम सुमहास्वनाय नमः वाम महाप्रसादाय नमः वाम दमनाय नमः वाम शत्रुघ्ने नमः वाम श्वेतपिङ्गलाय नमः वाम पीतात्मने नमः वाम परमात्मने नमः वाम प्रयतात्मने नमः वाम प्रधानदृशे नमः वाम सर्वपार्श्वमुखाय नमः वाम प्रयक्षाय नमः वाम सर्वधारणपराय नमः वाम चराचरात्मने नमः वाम सूक्ष्मात्मने नमः वाम अमृतघोरुषेश्वराय नमः वाम साध्यर्षे नमः वाम आदित्यवसवे नमः वाम विवस्वत्सवितृमृताय नमः वाम व्यासाय नमः वाम सर्वसुसंक्षेप विस्तराय नमः वाम पर्ययनराय नमः वाम कर्तवे नमः वाम संवत्सराय नमः वाम मासाय नमः वाम पक्षाय नमः वाम संख्या समापनाय नमः वाम कलाय नमः वाम काष्ठाय नमः वाम लवेभ्यो नमः वाम मात्राभ्यो नमः वाम मुहूर्ताक्षपाभ्यो नमः वाम क्षणेभ्यो नमः वाम विश्वक्षेत्राय नमः वाम प्रजाबीजाय नमः वाम लिंगाय नमः वाम आद्य निर्गमाय नमः वाम सते नमः वाम असते नमः वाम व्यक्ताय नमः वाम अव्यक्ताय नमः वाम पित्रे नमः वाम मात्रे नमः वाम पितामहाय नमः वाम स्वर्गद्वाराय नमः वाम प्रजाद्वाराय नमः वाम मोक्षद्वाराय नमः वाम त्रिविष्टवाय नमः वाम निर्वाणाय नमः वाम आदनाय नमः वाम ब्रह्मलोकाय नमः वाम परागते नमः वाम देवासुर विनिर्मात्रे नमः वाम देवासुरपरायणाय नमः वाम देवासुर गुरवे नमः वाम देवाय नमः वाम देवासुर नमस्कृताय नमः वाम देवासुर महामात्राय नमः वाम देवासुर गणाश्रयाय नमः वाम देवासुर गणाध्यक्षाय नमः वाम देवासुर गणाग्रण्ये नमः वाम देवादिदेवाय नमः वाम देवर्षये नमः वाम देवासुर वरप्रदाय नमः वाम देवासुरेश्वराय नमः वाम विश्वाय नमः वाम देवासुर महेश्वराय नमः वाम सर्वदेवमयाय नमः वाम अचिन्त्याय नमः वाम देवतात्मने नमः वाम आत्मसंभवाय नमः वाम उद्भिदे नमः वाम त्रिविक्रमाय नमः वाम वैद्याय नमः वाम विरजाय नमः वाम नीरजाय नमः वाम अमराय नमः वाम ईड्याय नमः वाम हस्तीश्वराय नमः वाम व्याघ्राय नमः वाम देवसिंहाय नमः वाम नरसभाय नमः वाम विबुधाय नमः वाम अग्रवराय नमः वाम सूक्ष्माय नमः वाम सर्वदेवाय नमः वाम तपोमयाय नमः वाम सुयुक्ताय नमः वाम शोभनाय नमः वाम वज्रिणे नमः वाम प्रसानां प्रभवाय नमः वाम अव्ययाय नमः वाम गुहाय नमः वाम कान्ताय नमः वाम निजसर्गाय नमः वाम पवित्राय नमः वाम सर्वपावनाय नमः वाम शृङ्गिणे नमः वाम शृङ्गप्रियाय नमः वाम बभ्रवे नमः वाम राजराजाय नमः वाम निरामयाय नमः वाम अभिरामाय नमः वाम सुरगणाय नमः वाम विरामाय नमः वाम सर्वसाधनाय नमः वाम ललाटक्षाय नमः वाम विश्वदेवाय नमः वाम हरिणाय नमः वाम ब्रह्मवर्चसे नमः वाम स्थावरपतये नमः वाम नियमेन्द्रियवर्धनाय नमः वाम सिद्धार्थाय नमः वाम सिद्धभूतार्थाय नमः वाम अचिन्त्याय नमः वाम सत्यव्रताय नमः वाम सुतये नमः वाम व्रताधिपाय नमः वाम पराय नमः ॐ ब्रह्मणे नमः ॐ भक्तानां परमागतये नमः ॐ विमुक्ताय नमः ॐ मुक्ततेजसे नमः ॐ श्रीमते नमः ॐ श्रीवर्धनाय नमः ॐ जगते नमः ॐ शिवाय नमः। बोले शंकर भगवान की, बोलिए राष्ट्रांति अधिवर्य मंत्र शिरोमणि वचन से सदगुरु भगवान ये राष्ट्रांति अधिवर्य डॉक्टर बसंत विजय जी महाराजा की। પ્રભુ થારા નામ છે હજાર, કયા નામે લખવી કંકોતરે. પ્રભુ તારા નામ છે હજાર, કયા નામે લખવી કંકોતરી. देखो, आपके घर में कोई विवाह हो, बेटी की, बेटे की, और प्रभु को अगर आपको अपनी मुहूर्त की पत्रिका रखनी हो, आमंत्रण देना हो, तो किन किन नामों की दोगे? वो भी प्रभु किसी मंदिर में जाके, महाकालेश्वर में, विश्वनाथ में देखोगे, सुबह अलग ही रूप में दिखते हैं, दोपहर में अलग ही रूप में दिखते हैं, शाम में अलग ही रूप में दिखते हैं। कोई गुजराती बैठे हैं? गुजराती कोई है गुजरात के? બીજા સવારના ને બીજા બપોરમાં, બીજા સવારના ને બીજા બપોરના, સાંજ તમે દીખો છો બીજા સ્વરૂપમાં, સાંજ તમે દીખો છો બીજા સ્વરૂપમાં, પડ્યો મને આજ થારો કામ, પડ્યો મને આજ તારો કામ, કયા નામે લખવી કંકોતરી. देखो, इस नाम को बनाने में नारायण भगवान ने कितना मेहनत किया होगा। एक एक नाम के कई अर्थ, कई तात्पर्य। शिव सहस्र नाम का भावार्थ पढ़ोगे, एक नाम के मात्राभ्यो नमः, अक्षर में जो मात्रा है आप हो, अक्षरेभ्यो नमः, क्षणेभ्यो नमः, एक एक क्षण आप ही हो, मुहूर्तेभ्यो है नमः, दुनिया के जितने मुहूर्त निकाले जाते हैं, ये शंकर सभी मुहूर्त आप ही हो, मासेभ्यो नमः, 12 महीना आप ही हो, वर्षेभ्यो नमः, 64 वर्ष कहे जाते हैं, सब 60 वर्ष आप ही हो, हर चीज। पक्षेभ्यो नमः, शुक्ल पक्ष और कृष्ण पक्ष आप ही हो, तिथिभ्यो नमः, हर तिथि आप ही हो। कितने इन नामों के अर्थ हैं। हम तो घड़घड़ घड़घड़ पढ़ते चले गए, लेकिन ये नाम समझाने के लिए हजार जन्म चाहिए अगर अर्थ समझा लो तो। एक एक नाम समझाने एक अर्थ कम पड़े।